हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयङ्गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकारामार्द्राञ्ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णान्तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षुत्पिपासामलाम् ज्येष्ठामलक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान्निर्नुद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपह्वये श्रियम् मनसः काममाकूतिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशाः कर्दमेन प्रजा भूता मयि सम्भवकर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपसृजन् विस्निग्धा निचिक्लीतपस मे गृहे निज देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह आर्द्रायः करिणी यष्टिम् सुवर्णाम् हे मम नमो शुचि नमो नो मुस्ते सर्व देवानां वरदाशि परिप्रिय जा गृहीत्व प्रपन्नानां श्यामे भुवात्व दधर्चना नम एष स्वचन्दन पुष्प बिल्व पत्राञ्जलि प्रेम महालक्ष्मी दिव्याये नमः सबाई फूल चुबिते देवें छोड़बें ना एई करे पड़बें Amare di
Vajuhuyanajyanmaham Suktam panchatasarchanca Srikamasatatanjapet Padmanane padmahuru padmakshi padmasambhave Tanme bhajasi padmakshi yena saukhyan labhamyaham Aswadhaji godhaji dhanadhaji mahadhane Dhanam me jushatan devi sarvakamam shadehi me Padma anane padma vipadma patre padma priye padma dalayatakshi Vishwapriye Vishnumano Anukule Tvatpada Padmam Vajisannidhatsva Putra Pautra Dhanandhanyam Hastyashwadi Gaverath Thank you.